हरिः ओम अस्मे रुद्रामेह नाबर्बतासो व्रतरहतिये भरहूतौ सजोखाः जहा शग्नो सते स्तुवते धायि वज्र इन्द्रज्येष्ठा अस्माववन्तु देवाः शन्नो देवीरभिष्टय आपो भवन्तु पीतये शञ्जोरविस्रवन्तु नः मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूतमुख्यं श्रीरामदूतं शरणं प्रपद्ये। गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरः गुरुः साक्षात् परब्रह्म तस्मै श्री गुरवे नमः। सद्गुरु साईनाथ देवताभ्यो नमः। सायं पूजनार्थे चरणकमलेभ्यो नमः। चन्दनं समर्पयामि त्वाङ्गन्धर्वा अखडौ स्वामिन्द्रस्त्वां बृहस्पतिः त्वामोखधे सोमो राजा विद्वान्यक्ष्मादमुच्यत। चन्दनं समर्पयामि चन्दनस्योपरि अक्षतां समर्पयामि कुलायिनी घृतवती पुरन्धिः स्योने सीदसदने पृथिव्याः अभित्वा रुद्रावसवो गृह्णन्त्विमा ब्रह्मपीपिः सौ भगायाश्विनाध्वर्जूषा दयतामिह त्वा हरिद्रादि सकलसौभाग्यमाङ्गलिकद्रव्याणि समर्पयामि ऋतुकालोद्भवपुष्पाणि समर्पयामि सेवन्तिका बकुलजम्बकपाटलाब्जैः पुन्नागजातिकरवीररसालपुष्पैः बिल्वप्रवालतुलसीदलमालतीभिः स्वां पूजयामि जगदीश्वर मे प्रसीद। ऋतुकालोद्भव पुष्पाणि समर्पयामि सायङ्काले नैवेद्यः